यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमतदीपिकाम् श्रीवेङ्कटेशङ्करिशैलनाथं श्रीदेवराजं घटिकाद्रिसिंहं कृष्णेन साकं यतिराजमीडेः स्वप्ने च दृष्टान् मम देशिकेन्द्रान् पारायणमण्डला श्रीमन्नारायण एव चिरचिद्विशिष्टाद्वैतं तत्त्वं भक्तिप्रपत्तिभ्यां प्रपन्नः एव उपायः अप्राकृतदेशविशिष्टः स एव प्राप्यः इति वेदान्तवाक्यैः प्रतिपादयताम् व्यासबोधाय नृहदेव भारुजि ब्रह्मनन्दिद्रविडाचार्य श्रीपराङ्कुशनाथयामुन यतीश्वरप्रभृतीनां मतानुसारेण बालबोधार्थं वेदान्तानुसारिणी यतीन्द्रमतदीपिकाख्या शारीरिकपरिभाषा महाचार्यकृपावलम्बिना मया यथामतिसङ्ग्रहेण प्रकाश्यते सर्वं पदार्थजातं प्रमाणप्रमेयभेदेन द्विधा भिन्नं प्रमाणानि त्रीण्येव प्रमेयं द्विविधं द्रव्याद्रव्यभेदात् द्रव्यं द्विविधं जडमजडं चेति जडं च द्विविधं प्रकृतिः कालश्चेति प्रकृतिश्चतुर्विंशतितत्त्वात्मिका कालस्तु उपाधिभेदात् त्रिविधः उपाधिभेदेन त्रिविधः अजडं तु द्विविधं पराक् प्रत्यक्षेति परागविद्विविधा नित्यभूतिः धर्मभूतज्ञानं चेति प्रत्यगपि द्विविधः जीवेश्वरभेदात् जीवस्त्रिविधः बद्धमुक्तनित्यभेदात् बद्धो विद्विविधः बुभुक्षुः मुमुक्षुभेदात् बुभुक्षुर्द्विविधः अर्थकामपरो धर्मपरश्चेति धर्मपरो द्विविधः देवतान्तरपरो भगवत्परश्चेति मुमुक्षुर्द्विविधः कैवल्यपरो मोक्षपरश्चेति मोक्षपरो द्विविधः भक्तः प्रपन्नश्चेति प्रपन्नश्च द्विविधः एकान्ती परमैकान्ती चेति परमैकान्ती द्विविधः दृप्तार्थभेदात् ईश्वरः पञ्चधा परव्यूहविभवान्तर्याम्यर्चावतारभेदात् पर एकधा व्यूहश्चतुर्धा वासुदेवः सङ्घर्षणप्रद्युम्नानुरुद्धभेदात् केशवादव्यूहान्तरम् अत्रैवान्तर्भवति मत्स्यादयो विभवाः पुनरनन्ता अन्तर्यामी प्रतिशरीरमवस्थितः अच्चावतारस्तु श्रीरङ्गवेङ्कटाद्रिहस्तिगिर्यादवाद्रिघटिकाचलादिषु सकलमनुजनयनविषयताङ्गतो मूर्तिविशेषः अद्रव्यन्तो सत्वर्यस्तमः शब्दस्पर्शरूपरसगन्धसंयोगशक्तिभेदाद्दशदैवा एवम् उद्दिष्टानुमुद्देशक्रमेण लक्षणपरीक्षे क्रियेते तत्र प्रमाकरणं प्रमाणं लक्ष्यं प्रमाकरणत्वं लक्षणं यथावस्थितव्यवहारानुगुणज्ञानं प्रमालक्ष्यं यथावस्थितव्यवहारानुगुणज्ञानत्वं लक्षणं ज्ञानं प्रमेयो ज्ञानं प्रमा इत्युक्ते शक्तिकायाम् इदं रजतम् इति ज्ञाने अधिव्याप्तिः अत उक्तं व्यवहारानुगुणमिति एवमपि तत्रैवादिव्याप्तिः भ्रान्तिदशायामिदं रजतमिति व्यवह्रियमाणत्वात् अत उक्तं यथावस्थितेति यथावस्थितपदेन संशयान्यथा ज्ञानविपरीतज्ञानव्यावृत्तिः धर्मिग्रहणे मिथो विरुद्धानेकविशेषस्फुरणं संशयः यथा ऊर्ध्वता विशिष्टे स्थाणुर्वा पुरुषो वा इति ज्ञानम् अन्यथा ज्ञानं नाम धर्मविपर्यासः यथा कर्तृत्वेन भासमाने आत्मनि कुयुक्तुभिः कर्तृत्वस्य भ्रान्तत्वोपपादनं विपरीतज्ञानं नाम धर्मिविपर्यासः यथा वस्तुनो वस्त्वन्तरज्ञानम् लक्षणस्य त्रीणि दूषणानि सन्ति अव्याप्त्यतिव्याप्त्यसम्भवभेद असम्भवश्चेति लक्ष्यैकदेशे लक्षणस्य आवर्तमानम् अव्याप्तिः लक्ष्यैकदेशे लक्षणस्यावर्तनमतिव्याप्तिः लक्ष्यैकदेशे लक्षणस्यावर्तनम् अव्याप्तिः लक्ष्यादन्यत्र वर्तमानत्वमतिव्याप्तिः लक्ष्ये क्वापि अवर्तमानत्वम् असम्भवः यथा जीवो गुणत्रयविषवश्यः इत्युक्ते अव्याप्तिः ज्ञानगुणक इत्युक्ते अतिव्याप्तिः चक्षुर्विषयो जीव इत्युक्ते असम्भव एव अत्र उक्तदूषणत्रयाभावात् प्रमालक्षणं सुस्थम् साधकतमं करणम् अतिशयितं साधकं साधकतमं
यस्मिन् सत्यविलम्बेन ज्ञानमुत्पद्यते तदतिशयताम् इत्युच्यते तेन प्रमाकरणं प्रमाणमिति सिद्धम् अनधिकतार्थगन्त्रे प्रमाणम् इत्यादिकन्तो तत्तद्वादिभिरेव निरस्ततत्त्वादनादरणीयम् तानि तानि प्रमाणानि प्रमाणानि प्रत्यक्षानुमानशब्दाख्यानि त्रीण्येव तत्र साक्षात्कारिप्रमाकरणं प्रत्यक्षम् अनुमानादिव्यावृत्त्यर्थम् अनुमानादिव्यावृत्त्यर्थं साक्षात्कारीति दुष्टेन्द्रियजन्यव्यावृत्त्यर्थं प्रमेति तच्च प्रत्यक्षं द्विविधं निर्विकल्पकसविकल्पकभेदात् निर्विकल्पकन्नाम गुणसंस्थानादिविशिष्टप्रथमपिण्डग्रहणं सविकल्पकन्तु सप्रत्यवमर्शं गुणसंस्थानादिविशिष्टद्वितीयादिपिण्डग्रहणम् उभयमपि एतद्विशिष्टविषयमेव अविशिष्टग्राहिणो ज्ञानस्य अनुपलम्भात् अनुपपत्तेश्च ग्रहणप्रकारस्तु आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन इन्द्रियाणां प्राप्य प्रकाशकारित्वनियमात् अतो घटादिरूपार्थस्य चक्षुरादीन्द्रियस्य च सन्निकर्षे सति अयं घटः पट इति चाक्षुषज्ञानं जायते एवं स्पार्शनप्रत्यक्षादयोऽपि द्रव्यग्रहणे संयोगसम्बन्धः संयोगः द्रव्यगतरूपादिग्रहणे समवायानङ्गीकारात् संयुक्ताश्रयणं सम्बन्धः निर्विकल्पकसविकल्पकभिन्नं प्रत्यक्षं द्विविधम् निर्विकल्पकसविकल्पक इंगिनाण ಇಲ್ಲ निर्विकल्पकसविकल्पकभिन्नं प्रत्यक्षं द्विविधम् अर्वाचीनम् अनर्वाचीनं चेति अर्वाचीनं पुनर्द्विविधम् इन्द्रियसापेक्षं तदनपेक्षं चेति तदनपेक्षं द्विविधं स्वयं सिद्धं दिव्यं चेति स्वयं सिद्धं योगजन्यं दिव्यं भगवत्प्रसादजन्यं स्वयं अनर्वाचीनं तु इन्द्रियानपेक्षं नित्यमुक्तेश्वरज्ञानम् अनर्वाचीनं तु अनर्वाचीनं प्रसङ्गादुक्तम् एवं साक्षात्कारिप्रमाकरणं प्रत्यक्षम् इति सिद्धम् प्रत्यक्षस्यैव निर्विकल्पकसविकल्पकभेदेन विभागम् उपपाद्य इदानीं तस्यैव प्रत्यक्षस्य अवान्तरविभागमपि दर्शयति अन्यप्रकारेणापि इदं प्रत्यक्षं विभज्य अवगन्तुं शक्यते इत्यर्थः किमिति अर्वाचीनप्रत्यक्षम् अनर्वाचीनप्रत्यक्षम् इति अर्वाचीनं न अर्वाचीनम् अनर्वाचीनम् उभयोर्मध्ये भेदः अर्वाक् इति चेत् आनन्तरिकम् इत्यर्थः लौकिकम् इत्यर्थः न अर्वाचीनम् इति चेत् तदानीं तत्प्रत्यक्षम् अनर्वाचीनं प्रत्यक्षं भवति तो अर्वाचीनम् इति चेत् प्राचीनं न इत्यर्थः पूर्वजं न इत्यर्थः सनातनं न इत्यर्थः तदेव अर्वाचीनं प्रत्यक्षम् तत्र किं भवति इन्द्रियम् अपेक्ष्य प्रत्यक्षं भवति कदाचित् इन्द्रियम् अपेक्ष्यापि न भवति यथा अस्माकं प्रत्यक्षम् अर्वाचीनं प्रत्यक्षम् इन्द्रियम् अपेक्ष्यैव प्रत्यक्षं भवति अस्माकं मध्ये एव केचन सिद्धाः पुरुषाः भवन्ति चेत् अथवा किमपि अधिकं सामर्थ्यं येषु वर्तते तेषां कृते इन्द्रियापेक्षां विनैव प्रत्यक्षं जायते इन्द्रियस्य अपेक्षा न भवति तेषां कृते
तदानीं तत् अनपेक्षप्रत्यक्षम्। अस्माकं प्रत्यक्षम् इन्द्रियापेक्षं प्रत्यक्षम्। इन्द्रियमस्ति चेदेव वयं द्रष्टुम् अवगन्तुं शक्नुमः। यदि इन्द्रियं न भवति तर्हि वयं प्रत्यक्षात्मकं ज्ञानं प्राप्तुं न शक्नुमः। इन्द्रियम् अनपेक्ष्यापि केषाञ्चित् कृते प्रत्यक्षं भवति। तत्प्रत्यक्षं केषाञ्चित् कृते सिद्धं भवति। ते स्वकीयसामर्थ्येन तपोबलेन यस्याः कस्याः अपि विद्यायाः बलेन तादृशं सामर्थ्यं प्राप्नुवन्ति। ते अत्र उपविश्यैव चक्षुः निमील्य एकं क्षणं ध्यानं कृत्वा तत्पुरतः विद्यमानस्य पुरुषस्य पूर्ववृत्तान्तादिकं सर्वमपि ह्यस्तनं यत् प्रवृत्तं तदपि ते उपपादयन्ति। तत्प्रत्यक्षं स्वयं सिद्धं प्रत्यक्षं। केषाञ्चित् कृते दिव्यशक्तिः भवति। दिव्यशक्तिः इति चेत् दैवबलात् प्राप्नुवन्ति तादृशं सामर्थ्यं, देवानुग्रहेण इत्यर्थः। दैवानुग्रहेण प्राप्तं तत्तादृशं प्रत्यक्षम् इन्द्रिय अनपेक्षं प्रत्यक्षम्। एवञ्च अर्वाचीनं प्रत्यक्षं यद्वर्तते तत् इन्द्रिय अपेक्षम् इन्द्रियनिरपेक्षम् इत्येवं रूपेण द्विविधं भवति। इन्द्रियापेक्षम् अर्वाचीनं प्रत्यक्षम् अस्माकम्, इन्द्रिय अनपेक्षं प्रत्यक्षं सिद्धपुरुषाणां दिव्यपुरुषाणां च। यथा दिव्यपुरुषाः देवाः इन्द्रिय अनपेक्षमेव प्रत्यक्षं प्राप्नुवन्ति। नारदादयः महर्षयः अपि दिव्यपुरुषाः। देवाः अपि ते दिव्यबलेनैव सर्वं प्रत्यक्षं प्राप्नुवन्ति। अत्रैव उपविश्य लोकान्तरे किं प्रवर्तते इति जानन्ति। तत्प्रत्यक्षं दिव्यं प्रत्यक्षम्। देवतिर्यं मनुष्यस्थावररूपेणैव खलु चेतनाः भवन्ति। अतः देवानां सविधे विद्यमानं प्रत्यक्षं यद्वर्तते तत् दिव्यं प्रत्यक्षम्। अस्माकं पुरुषाणां मध्ये एव केचन स्वकीयसिद्ध्या यत्तादृशं प्रत्यक्षं प्राप्नुवन्ति तत्प्रत्यक्षं स्वयं सिद्धं प्रत्यक्षम् इत्येवं रूपेण वक्तुं शक्यते। अतः तद् दर्शयति इन्द्रियानपेक्षं स्वयं सिद्धं प्रत्यक्षं दिव्यं प्रत्यक्षम् इत्येवं रूपेण द्विविधम्। स्वयं सिद्धं प्रत्यक्षं योगबलेन जन्यं, स्वकीयतपोबलेन स्वकीययोगबलेन काचन विद्यायाः अतिशायितबलेन ते तत्तादृशं प्राप्नुवन्ति। दिव्यम् इति चेत् भगवद्दिव्यं दिवि देवः देवात् प्राप्यम् इत्यर्थः। अतः तत् भगवत्प्रसादात् प्राप्यम् इत्यर्थः। भगवानेव तत्तादृशं सामर्थ्यं जन्मकालादेव अनुगृह्णाति केषाञ्चित् कृते, दिव्यपुरुषाणां कृते। तत्तादृशं प्रत्यक्षं दिव्यं प्रत्यक्षम् इत्यर्थः, भगवत्प्रसादजन्यं प्रत्यक्षम् इत्यर्थः। तर्हि अर्वाचीनं तु एवमभूत्। अनर्वाचीनं कीदृशम् इति चेत् अनर्वाचीनं तु इन्द्रियानपेक्षं नित्यमुक्तेश्वरज्ञानं न अर्वाचीनम् अनर्वाचीनं प्राचीनम् इत्यर्थः, सनातनम् इत्यर्थः। केषां तज्ज्ञानं नित्यानां मुक्तानां कृते च यज्ञानं भवति तज्ज्ञानम् अनर्वाचीनं। तत् प्रत्यक्षात्मकमेव ज्ञानं तेषां कृते। मुक्तानां कृते नित्यानां कृते सर्वलोकप्रत्यक्षं सार्वकालिकरूपेण अथवा यथा चिन्तयन्ति यदा चिन्तयन्ति तदा तेषां कृते भवति। तत्तादृशं ज्ञानं नित्यमुक्तेश्वरज्ञानम् इत्युच्यते। तदेव सनातनं प्रत्यक्षम् इत्यर्थः। नित्यमुक्तानां प्रत्यक्षज्ञानम् इदानीं किमर्थमुक्तमिति चेत् अग्रे यद्यपि नित्यानां मुक्तानां च प्रकरणं यदायाति तत्र उपपाद्यते, तथापि अत्र प्रसङ्गादुक्तम्। अनर्वाचीनप्रत्यक्षस्य सनातनप्रत्यक्षस्य इदानीं विषयः नास्ति। यद्यपि इन्द्रियमपेक्ष्य इन्द्रियम् अनपेक्ष्य च यद्भवति सिद्धपुरुषाणां सामान्यजनानां च तादृशं प्रत्यक्षमेव अत्र उपपादनीयं।
तथापि अनर्वाचीनप्रत्यक्षविषयः अत्र प्रसङ्गात् उपपादितः। अन्ततो गत्वा प्रत्यक्षम् इति चेत् साक्षात्कारी, साक्षात् वस्तुनः यथावत् इन्द्रियादिद्वारा ग्रहणं भवेत् तत्तादृशमेव प्रत्यक्षं साक्षात्कारी प्रत्यक्षम् इत्यर्थः। तादृशं साक्षात्कारी प्रत्यक्षमेव इदानीं प्रत्यक्षस्य स्वरूपरूप उपपादनपुरस्सरम् उपपादितम् इत्यर्थः। एवञ्च प्रत्यक्षस्य सविकल्पकनिर्विकल्पकभेदः, सविकल्पकनिर्विकल्पकभेदविषये नैयायिकापेक्षया अस्माकम् अनितरसाधारणं निरूपणं, तदनन्तरं प्रत्यक्षम् इत्याकारकं यद्वर्तते तत् साक्षात्कारी प्रत्यक्षमेव भवति, तत्र इन्द्रियजन्यत्वं, इन्द्रिय अनपेक्षं योगजन्यं, भगवत्प्रसादजन्यम् इत्यादिरूपेण तदीयविभागः। एवम् अनर्वाचीनप्रत्यक्षं नित्यमुक्तेश्वराणां प्रत्यक्षम् इत्याकारकं तत्त्वम्, एतत् सर्वं निरूप्य क्रमेण इदानीं प्रत्यक्षे एव योऽयं विभागः वर्तते अपरः स्मृतिः इत्याकारकः, तस्य स्मृतेः प्रत्यक्षापेक्षया भिन्नरूपेण केचन दार्शनिकाः निरूपयन्ति। तत् अध्यात्मशास्त्र पारंगतैः विशिष्टाद्वैतिभिः वेदान्तिभिः नाङ्गीक्रियते। स्मृतिरपि प्रत्यक्षमेव, स्मृतेः अपि प्रत्यक्षे एव अन्तर्भावः। किमर्थम् इति चेत् स्मृतिः कस्य भवति? दृष्टस्यैव भवति। दृष्टस्य स्मृतिः इति चेत् तस्य केवलम् अनुसन्धानं, तत् प्रत्यक्षसदृशमेव भवति, प्रत्यक्षमेव भवति। अहम् इदानीम् आलयं प्रविश्य भगवतः दिव्यमङ्गलविग्रहस्य आपादमस्तकं दर्शनमकरवम्, गृहमागत्य तस्यैव अहं स्मरणं करोमि, अनुसन्धानं करोमि, उपासनं करोमि, वारं वारं सततं च चिन्तनं करोमि। तदानीं तमेव दिव्यमङ्गलविग्रहं स्मरामि। स्मरामि इति चेत् कोऽर्थः? दृष्टस्यैव स्मरणं भवति, अदृष्टस्य न भवति। तत् सर्वेपि अङ्गीकुर्वन्ति। अदृष्टस्य इदं दृष्टस्यैव इदं स्मरणम् इत्याकारकं दृष्टरूपमेव भवति चेदेव फलदायकं। यथा दृष्टं तथैव स्मरणं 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 सततं स्मरणं तदेव उपासनम्। उपासनं प्रत्यक्षरूपं नास्ति चेत् साक्षात्कारः अपि प्रत्यक्षरूपः न भवति। अतः उपासनमित्याकारकं स्मृतिसन्ततिरूपं, ध्यानम् इत्याकारकं स्मृतिसन्ततिरूपं प्रत्यक्षस्यैव अनुस्यूतरूपेण ग्रहणम्। अतः तत् ध्यानम् उपासनम् इत्याकारकं प्रत्यक्षसदृशमेव भवति, प्रत्यक्षमेव भवति इत्यर्थः। अत एव ध्यानम् इति चेत् तैलधारावदविच्छिन्नस्मृतिसन्ततिः। उपासनं नाम किमिति चेत् साक्षात् दृष्टं यादृशं तदेव इत्यर्थः। अतः स्मरणं प्रत्यक्षात् भिन्नं नास्ति, स्मरणं प्रत्यक्षमेव। प्रत्यक्षात् जायते स्मरणं तत् भिन्नम् इत्येवं रूपेण नैयायिकाः उपपादयन्ति। प्रत्यक्षात् जायमानम् अपरं ज्ञानं न तत्, प्रत्यक्षस्यैव अनुसन्धानसरणिः इत्यर्थः। अतः वदति ननु
यथावस्थितव्यवहारानुगुणं ज्ञानं प्रमा इत्युक्तम् एवञ्च स्मृतेरपि यथावस्थितव्यवहारानुगुणज्ञानत्वेन प्रामाण्यात्। पश्यतु, प्रमा नाम किं? यथावस्थितव्यवहारानुगुणं ज्ञानं प्रमा। यथा अवस्थितं, यथा व्यवहारः कृतः तथैव ज्ञानमपि भवेत्। यथा अवस्थितं तथैव व्यवहारः तथैव ज्ञानं, तदेव प्रमा। मंदिरे दृष्टस्य दिव्यमंगलविग्रहस्य यथा अवस्थितस्य व्यवहारः क्रियते मंत्रेण, तस्यैव अनुसंधानं क्रियते, अन्यस्य न। तदेव ज्ञानं तत् स्मृतिरपि। यथावस्थितव्यवहारानुगुणज्ञानत्वरूपप्रमालक्षणस्य प्रत्यक्षे यथा वर्तते तथैव स्मृतौ अपि विद्यमानत्वात् स्मृतिरपि यथार्थज्ञानमेव, अयथार्थज्ञानं तु नास्ति। प्रमा एव, अप्रमा तु न। प्रमात्वेन प्रामाण्यात् स्मृतेरपि प्रमाणत्वेन परिगणनाच्च। स्मृतिरपि प्रमाणमेव। प्रत्यक्षं यथा प्रमाणं तथा प्रमाणं स्मृतिः। किमर्थमिति चेत् दृष्टस्यैव खलु अनुसन्धानं करोति। दृष्टस्य इति चेत् यथा दृष्टस्य, यथावस्थितस्य यथा तथैव व्यवहारः, व्यवहृतस्यैव तत्र ज्ञानं, स्मृतिरूपं ज्ञानं संस्कारेण भवति। परन्तु संस्कारः अपि यथा प्रत्यक्षं तथैव खलु भवति। अस्मत्कृते संस्कारः कथं भवति? यथा वयं दर्शनं कृतवन्तः तथैव। मन्दिरं गत्वा गर्भगृहस्य पुरस्तात् तिष्ठमानाः सन्तः दर्शनकरणावसरे, साक्षात्कारकरणावसरे अस्तव्यस्तता भवति चेत् अनुसन्धानमपि अस्तव्यस्तमेव भवति। नाम कोऽर्थः? संस्कारः तादृशः पूर्णरूपेण मुद्रितः नास्ति। अतः अस्मिन् दिने वस्त्रस्य वर्णः कः इति चेत् संस्मरणे वयं किञ्चिदिव इतस्ततः चिन्तयामः। अतः दर्शनं यथा तथैव स्मरणं भवति, तत्र सन्देहो नास्ति। दर्शनं यथावस्थितं प्रमात्मकं चेत् स्मरणमपि यथावस्थितं प्रमात्मकमेव। अतः स्मरणस्य पृथक् प्रामाण्यं नास्ति। प्रत्यक्षसदृशमेव प्रत्यक्षरूपमेव प्रामाण्यं स्मरणस्यापि। अतः स्पष्टयति स्मृतेरपि प्रमाणत्वेन परिगणनाच्च त्रीण्येव प्रमाणानि इति। कथं प्रतिपाद्यते इति चेत् उच्यते स्मृतेः प्रामाण्याङ्गीकारेऽपि संस्कारसापेक्षत्वात् तस्याः प्रत्यक्षमूलत्वात् मूलभूते प्रत्यक्षेऽन्तर्भावः इति न पृथक् प्रमाणत्वकल्पनम्। पश्यतु, स्मृतिः अपि प्रत्यक्षवत् प्रमाणं भवति खलु। यदि पृथक् भवति परन्तु पृथक् प्रमाणत्वेन न। कथम् इति चेत् स्मृतेः प्रमाणम् अङ्गीक्रियते इति चिन्तयामः। स्मृतेः तु प्रमाणमस्त्येव। स्मृतिः कथं भवति? संस्कारात् भवति। यत् संस्कारः कथं भवति? प्रत्यक्षात् भवति। यदि दृष्टं तर्हि संस्कारः, यदा संस्कारः तदानीमेव स्मरणम्। एवञ्च स्मरणस्य संस्कारद्वारा प्रत्यक्षमेव मूलं भवति। प्रत्यक्षं मूलं चेत् प्रत्यक्षं यथा अभूत् तथैव संस्कारः तथैव स्मरणं।
प्रत्यक्षे क्लेशो अस्ति चेत् संस्कारेपि क्लेशः, अतः स्मरणेपि क्लेशः। सम्यक् स्मर्तुं न शक्नोति, सम्यक् अनुसन्धातुं तु सर्वथा न शक्नोति। अतः दर्शनं सम्यक् भवेत्, साक्षात्कारः सम्यक् भवेत्, तदानीमेव संस्कारः उत्तमः भवति। संस्कारः स्पष्टः चेत् स्मृतिरपि स्पष्टा भवत्येव इत्यर्थः। अतः संस्कारसापेक्षत्वात् तस्याः इत्येतत् स्मृतेः प्रत्यक्षमूलत्वात् स्मृतिः प्रत्यक्षमूला। अतः मूलभूतं यत् प्रत्यक्षं वर्तते तादृशप्रत्यक्षे स्मृतेः अन्तर्भावः। न पृथक् प्रमाणत्वकल्पनं, पृथग्रूपेण स्मृतेः प्रमाणत्वेन रूपेण स्वीकार्यत्वं नापेक्षितम् इत्यर्थः। अतः प्रमाणानि त्रीण्येव, प्रत्यक्षं, स्मरणं, पुनः अनुमानम्, अनन्तरं शब्दः इत्येवं रूपेणापि वक्तव्यस्य आवश्यकता नास्ति। अतः स्मृतेः प्रत्यक्षे अन्तर्भावः इत्येवं रूपेणैव स्वीकृत्य वक्तव्यम्। अथवा तैरुक्तरीत्या स्मृतिः प्रत्यक्षं द्विविधम्, अनुभवः स्मरणम् इत्येवं रूपेण वक्तव्यम्। अनुभवः स्मरणम् इत्युच्यते चेदपि अनुभवस्य पृथक् प्रामाण्यं, स्मृतेः पृथक् प्रामाण्यम् इति वक्तव्यं भवति। अनुभवजन्यत्वात् स्मरणस्य प्रामाण्यं, पृथक् तु स्वतन्त्ररूपेण प्रामाण्यं तु नास्ति। अतः मूलभूते अनुभवे एव, प्रत्यक्षात्मक अनुभवे एव तस्यापि स्मृतेः अपि अन्तर्भावः योग्यः। अतः पृथक् प्रामाण्यत्वकल्पनं परैः प्रोक्तरीत्या नाङ्गीकर्तव्यम् इत्यर्थः इति। तर्हि का नाम स्मृतिः? संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति खलु नैयायिकाः उपवर्णयन्ति। अतः तद्विषयकं विवेचनमपि कृत्वा दर्शयति। स्मृतिर्नाम पूर्वानुभवजन्यसंस्कारमात्रजन्यं ज्ञानं, तत्र च उद्बुद्धः संस्कारो हेतुः, संस्कारोद्बोधश्च सदृशादृश्यचिन्ताद्याः स्मृतिबीजस्य बोधकाः इत्युक्तप्रकारेण क्वचित् संस्कारसदृशदर्शनात् भवति, क्वचिददृष्टात्, क्वचित् चिन्तया, आदिशब्देन साहचर्यस्यापि ग्रहणात् तेनापि भवति। सादृश्यजा यथा देवदत्तयज्ञदत्तयोः सदृशयोः देवदत्तदर्शनेन यज्ञदत्तस्मृतिः, द्वितीया यथा यादृच्छिककालान्तरदेशान्तरानुभूतश्रीरङ्गादिदिव्यदेशस्मृतिः, तृतीया यथा चिन्त्यमाने सति श्रीवेङ्कटेशस्य कमनीयदिव्यमङ्गलविग्रहस्मृतिः, चतुर्थी तु सहचरितयोर्देवदत्तयज्ञदत्तयोर्मध्ये अन्यतरदर्शनेन तदन्यतरस्मृतिः। सम्यगनुभूतस्य सर्वस्य स्मृतिविषयत्वनियमः क्वचित् कालदैर्घ्यात् व्याध्यादिना वा संस्कारस्य प्रमोषात् स्मृत्यभावः। स्मृतिः यद्यपि प्रत्यक्षे अन्तर्भवति, सा स्मृतिः कथं जायते इति चेत् संस्कारमात्रात् जायते। इदं ज्ञानं, स्मरणं ज्ञानं, यथा प्रत्यक्षात्मकं ज्ञानं तथैव स्मरणं ज्ञानं, परन्तु अनुसन्धानरूपं ज्ञानम्। अनुसन्धानं कस्य भवति? प्रत्यक्षेण अवलोकितस्यैव भवति, प्रत्यक्षेण ज्ञातस्यैव भवति। प्रत्यक्षेण रसनेन्द्रियेण अनुभूतस्यैव क्षीरान्नमधुरमाधुर्यस्य स्मरणं भवति। स्मृतिः इति चेत् अनुभूतस्यैव। अनुभवः येन केनापि इन्द्रियेण भवितुमर्हति। चक्षुषा भवति चेत् चाक्षुषं प्रत्यक्षं, चाक्षुषप्रत्यक्षेण अवबुद्धस्य अनुभूतस्य
संस्कारात् स्मरणं भवति। अस्तु, संस्कारात् स्मरणं भवति चेत् विना संस्कारः तु स्मरणं न भवति। संस्कारः तु अस्ति बहूनां विषयाणां, तर्हि सर्वेषां विषयाणां स्मरणं भवति वा सर्वदा? सर्वदा सर्वविषयकस्मरणं भवति चेत् सः उन्मत्तः एव भवेत्। कदाचित् कस्यचित् विषयस्य संस्कार उद्बोधः जायते, तदानीं तस्य स्मरणं भवति। कदाचित् अस्मत्कृते दृष्टविषयस्यैव संस्कारस्य उद्बोधः एव न भवति। वदामः अपि, ओह सत्यं स्यात्, दृष्टं स्यात् परन्तु न स्मरामि इति वदामः। दृष्टं स्यात् परन्तु न स्मरामि नाम कोऽर्थः? संस्कारस्य प्रमोषो जातः, अतः न स्मर्यते। संस्कारस्य प्रमोषः कथं भवति चेत् व्याध्यादिना भवति, कालदैर्घ्यात् भवति। अग्रे तदेव वदति सः। अधिकः कालः भवति चेत् बहुकालमभूत् अतः न स्मरामि इति वदन्ति। कदाचित् मध्ये महाव्याध्यादिकम् आगतं चेत् पूर्वतनं किमपि स्मृतमेव न भवति। मध्ये मत्कृते काचन दीर्घव्याधिः समागता, अतः पूर्वतनं तत्तादृशं किमपि अहं स्मर्तुं न प्रभवामि इत्येव वदन्ति। संस्कारप्रमोषः। परन्तु संस्काररूपस्य कारणस्य अभावे स्मरणं तु न भवति। संस्कारस्य उद्बोधः भवति चेदेव स्मरणं। संस्कारम् उद्बुद्धं भवति चेत् स्मरणं। वदामः अपि, एतत् कृते स्मरणमेव न भवति, पश्यतु, यतोहि संस्कारो नास्ति। षड्वादनं जातं, सूर्यस्य अस्तमनमपि जातं, तथापि सन्ध्यापात्रविषयकस्मरणमपि एतत् कृते न भवति। किमर्थं? सन्ध्यां न कृतवान् खलु, एवमेव मन्दिरम् आगतवान् खलु। तर्हि चेत् संस्कारो नास्ति, किं कुर्मः इति वदामः। नाम कोऽर्थः? तादृशः द्विज आधारितः संस्कार उद्बोधः एतस्य कृते नाभूदित्यर्थः। येषां कृते भवति ते गतोस्तमर्कः इति चेत् झटित्येव सन्ध्यायाः स्मरणं कृत्वा गच्छन्ति तीर्थस्थानादिकम् अर्घ्यादिप्रदानार्थं, जपतपार्थम्, अनुष्ठानार्थं। यस्य यत्र संस्कारः सः तत्रैव गच्छति। कश्चित् गतोस्तमर्कः इति चेत् स्वकीयव्यापाराद्यर्थम् अन्यकार्यार्थमपि गच्छति, तदीयसंस्कारः तादृशः। परन्तु संस्कारस्य उद्बोधस्तु भवेदेव, अन्यथा स्मरणं तु न भवति। संस्कारस्य उद्बोधः कथं भवति इति चेत् तदानीं तत् शास्त्रोक्तं क्रमं दर्शयन्ति। सदृशादृष्टचिन्ताद्याः स्मृतिबीजस्य बोधकाः। स्मृतेः यत् बीजं संस्कारः तस्य उद्बोधकाः के? पश्यतु, प्रत्यक्षात् संस्कारः, प्रत्यक्षं नाम अनुभवः, अनुभवात् संस्कारः, संस्कारात् स्मरणं। संस्कारात् स्मरणमिति चेत् तत्पूर्वं संस्कारस्य उद्बोधः भवेत्। संस्कारम् इत्याकारकं स्मृतेः बीजं, स्मृतिबीजभूतस्य संस्कारस्य बोधकाः उद्बोधकाः के इति चेत् सदृशादृष्टचिन्ताद्याः। सदृशदर्शनं, द्वितीयम् अदृष्टं, तृतीया चिन्ता। चिन्ताद्याः इत्युक्तत्वात् आदिशब्देन साहचर्यस्य ग्रहणं। सदृशदर्शनेन संस्कार उद्बोधः भवति,
संस्कारस्य उद्बोधः नाम स्मृतेः बीजभूतसंस्कारस्य उद्बोधः इत्यर्थः। द्वितीयम् अदृष्टात् भवति संस्कारस्य उद्बोधः। तृतीयं संस्कारस्य उद्बोधः चिन्तया भवति। चतुर्थं साहचर्यात् भवति। तत्र एकैकं दर्शयति। संस्कारोद्बोधश्च सदृशादृश्यचिन्ताद्याः स्मृतिबीजस्य बोधकाः इत्युक्तप्रकारेण क्वचित् सदृशदर्शनात् भवति, क्वचित् अदृष्टात् भवति, क्वचित् चिन्तया भवति, क्वचित् साहचर्यात् भवति इत्यर्थः। सदृशात् कथं? सादृश्यजः संस्कारोद्बोधः। सदृशात् द्वौ स्तः, द्वौ सदृशौ, कदाचित् द्वौ पुत्रौ ट्विन्स् इति उच्यते खलु, तत्तादृशौ जातौ समानलक्षणौ, तदानीम् एकस्य दर्शनेन अपरस्य स्मरणं भवति। सादृश्यजा स्मृतिः। सदृशयोः देवदत्त यज्ञदत्तयोर्मध्ये देवदत्तस्य दर्शनेन यज्ञदत्तस्य स्मृतिः। सः कुत्र इति स्वयं पृच्छामः। तदानीं तस्य स्मरणं तत्कृते अभूत्, अत एव खलु सः कुत्र इति पृच्छति। अतः संस्कारस्य उद्बोधः सदृशदर्शनात् भवति। सदृशस्य एकस्य गोः दर्शनेन तत्समानस्य तेन सहैव विद्यमानस्य अन्यस्यापि गोः संस्मरणं भवति। अस्माकं गृहेपि एतादृशी एव गौः वर्तते इति तस्य स्मरणं भवति। कपिलायाः गोः दर्शनेन गृहे विद्यमानायाः कपिलायाः गोः अपि संस्मरणं भवति इत्यर्थः। सादृश्यजा। द्वितीया अदृष्टजा। अदृष्टात् इति चेत् अस्माकं पुण्यपापफलात्, अस्माकं पुण्यात् अथवा अस्माकं पापात् इत्यर्थः। यदा कदापि दिव्यदेशादिषु दर्शनं कृतम्, इदानीं तस्य स्मरणं भवति। अदृष्टात्, अस्माकं पुण्यादेव खलु भवति। विविधानां दिव्यदेशानां दर्शनं वयं कुर्मः, परन्तु दिव्यदेशेषु विराजमानस्य दिव्यमङ्गलविग्रहस्य तत्तादृशस्यैव यथार्थरूपेण अस्मत्कृते स्मरणं तु न भवति। कदाचित् भवति चेत् तत् यादृच्छिकमेव स्मरणं भगवदनुग्रहेणैव भवति, अस्माकं पुण्यफलेनैव भवति। कदाचित् एवमपि भवति खलु, तिरुवळ्ळूर् इति वदामः, परन्तु अन्य दिव्यक्षेत्रस्य देवस्यैव स्मरणं भवति। अस्माकं पुण्यफलं नास्ति, अतः तत् एवं भवति। पुण्यफलमस्ति चेत् तत् तादृशं भवति इत्यर्थः। अतः वदति अत्र यादृच्छिक कालान्तर देशान्तर अनुभूतस्य यदृच्छया। दिव्यदेशस्य साक्षात्कारः अपि दर्शनमपि यदृच्छया एव भवति, अस्माकम् इच्छया न भवति। अस्मत् पुण्यफलेन परमपुरुषस्य अनुग्रहेण भवति। तत्तादृश दिव्यदेशेषु विद्यमानस्य देवस्य श्रीरङ्गादिदिव्यदेशस्य स्मृतिः। दिव्यदेशे गतस्य दिव्यमङ्गलविग्रहस्य दिव्यदेशस्यापि स्मरणमेवमेव। एकदैव केरळप्रान्ते विद्यमानानां दिव्यदेशानां दर्शनं कृत्वा आयाति चेत् कदाचित् तिरुवट्टार् इति उच्यते, तिरुवनन्तपुरस्य स्मरणं भवति। तिरुवनन्तपुरम् इति उच्यते, तिरुवट्टार् दिव्यक्षेत्रस्य स्मरणं भवति। नाम किं भवति, अस्माकं पुण्यफलेन कदाचित् एवम् अस्तव्यस्तं भवति। पापफलेन, पुण्यफलेन साक्षात् तस्यैव दर्शनमपि भवति इत्यर्थः। नाम स्पष्टप्रतिपत्तिः, साक्षात्कारः, अनुदर्शनं, प्रेमपूर्वकमनुदर्शनम् अभूत् चेत् स्मरणमपि प्रेमपूर्वकं तादृशमेव यथार्थं भवति, अन्यथा तु न भवति इत्यर्थः। तृतीया यथा चिन्तया।
चिन्तय इति चेत् अनुसन्धानेन इत्यर्थः, ध्यानेन इत्यर्थः। चिन्त्यमाने सति श्रीवेङ्कटेशस्य कमनीयदिव्यमङ्गलविग्रहस्मृतिः। एवं स्मरणं कुर्वन्ति आपादशिखान्तं भगवद्दिव्यमङ्गलविग्रहे विद्यमानदिव्य आभूषणादिसहितस्य तस्य मङ्गलविग्रहस्य अनुसन्धानं वस्त्रादिमाल्यादिभूषितस्यापि तस्य अनुसन्धानं कर्तुं समर्थः। तत् कथं भवति? चिन्तया भवति, अनुसन्धानेन भवति, स्वकीय मनसः परिपूर्णरूपेण निवेशनेन तद्भवति इत्यर्थः। चिन्त्यमाने सति श्रीवेङ्कटेशस्य कमनीयदिव्यमङ्गलविग्रहस्मृतिः चिन्तया, तदानीं संस्कारस्य उद्बोधो भवति, स्मरणं भवति इत्यर्थः। दर्शनं यदा कदापि अभूत्, चिन्तनं करोति चेत् तस्य भवति इत्यर्थः। केषाञ्चित् कृते द्वयमन्त्रस्य अनुसन्धानम् आयाति चेदलं झटिति श्रीमन्नारायणस्य अस्य यतिराजसम्पत्कुमारस्य दिव्यमङ्गलविग्रहस्य स्मरणं भवति। चिन्त्यमाने सति अनुसन्धानं स्मरणम् इत्यर्थः। उद्बोधः, संस्कारस्य उद्बोधो भवति। अन्यदिव्यदेशेऽपि विद्यमानः परमपुरुषः स एव, तथापि एतन्मन्त्र अनुसन्धाने सति झटिति तस्यैव स्मरणं भवति। तत् चिन्तया भूयमानः कश्चन संस्कारोद्बोधः इति वक्तुं शक्यते। चतुर्थं तु वयं जानीमः एव, सहचरितयोः द्वयोर्मध्ये एकस्य दर्शनेन अपरस्य स्मरणं। सहचरितयोः युवयोः मध्ये एकस्य मन्दिरे दर्शनं कुर्मः चेत् पारायणमारब्धम्, अपरः कुत्र इत्येवं रूपेण झटिति पृच्छामः। सादृश्यसहचर्योर्मध्ये को भेदः? सादृश्यम् इति चेत् समानलक्षणविशिष्टयोः। सहचरितः इति चेत् सहैव विद्यमानयोः, सहचरणं तत्र सादृश्यम् इति चेत् समानलक्षणम् इति उभयोर्मध्ये भेदः। यत्र द्वौ समानलक्षणौ भवतः तदानीं सादृश्ययोः मध्ये, सहैव विद्यमानयोः समानलक्षणौ एव भवेयुः इति न नियमः। ते आच्चान् एवञ्च नच्चि इति उभयोः मडपळ्ळिकैङ्कर्ये साहचर्यं सायं समये वर्तते। एकस्य दर्शने अपरस्य स्मरणं भवति। तत्र साहचर्यमेव, समानलक्षणत्वं नास्ति। सः तु दीर्घकायः, एषः तु एवं नास्ति, अतः एवं रूपेण भेदः भवेदेव, समानलक्षणं न भवेत्। तथापि तत्र साहचर्यं वर्तते इत्यर्थः। इति क्वचित् कालदयः यत् एवञ्च तस्य सम्यग् अनुभूतस्य सर्वस्य स्मृतिविषयत्वनियमः स्पष्टः इति। परन्तु अनुभवः यादृशः भवति तस्यैव स्मरणं भवति, स्मरणं तस्यैव स्पष्टरूपेण भवति। नाम तस्यैव संस्कार उद्बोधः अपि स्पष्टरूपेण भवति इत्यर्थः। यस्य सम्यग् अनुभवः तस्यैव संस्कारः अपि सम्यक् भवति। सम्यक् संस्कारः यस्य अभूत् तस्य स्मरणं भवति। तादृशमेव स्मरणं भवति इत्यर्थः। तर्हि कदाचित् स्मरणं सम्यक् न भवति खलु, तदपि अस्ति खलु इति चेत् तत् कालदैर्घ्यात्, दीर्घः कालः भवति चेत् तदानीं स्मरणं न भवति। वयमपि वदामः खलु, इदानीं तद्ग्रन्थादिपाठने अस्मत्कृते उत्साहो नास्ति, पूर्वतनकाले अस्माभिः अधीतम्, इदानीं कदाचित् तद्विषयस्मरणादिकं भवति वा न वा, मास्तु इति त्यजामः। अनुस्यूतरूपेण तद्ग्रन्थस्य अनुसन्धानं वर्तते चेत्, पाठप्रवचनादिषु प्रवृत्तिः अस्ति चेत् तदानीं क्लेशो न भवति, स्मरणं भवति इत्यर्थः। कालदैर्घ्यात् संस्कारस्य प्रमोषो भवितुमर्हति, अथवा व्याध्यादिना वा भवति इत्यर्थः। संस्कारस्य व्याध्यादिना वा प्रमोषात् इति चेत् क्षीणबलात् इत्यर्थः। क्षीणतां प्राप्नोति खलु, प्रमुषितं भवति इत्यर्थः।
तदानीं स्मृत्यभावः इत्येवं रूपेणापि अस्माभिः ज्ञेयम् इत्यर्थः। अस्तु, स्मृतिर्भवतु, अपरमपि एकं ज्ञानमस्ति खलु, प्रत्यभिज्ञानम् इत्याकारकं ज्ञानं। तत् प्रत्यक्षमपि न स्मरणमपि न, अपि तु प्रत्यक्षस्मरणयोः मेलनं तत्र अस्ति। प्रत्यक्षस्मृत्योः मिलितं ज्ञानम् एकं वर्तते, तत् प्रत्यभिज्ञानम् इत्येवं रूपेण वदामः। तर्हि तत् प्रत्यभिज्ञानात्मकं ज्ञानं पृथग् वा, तदपि प्रत्यक्षे अन्तर्भवति वा? प्रत्यक्षस्मृत्योः विद्यमानत्वात् स्मृतौ अन्तर्भवति वा इत्येवं रूपेण जिज्ञासे समुत्पन्ने प्रत्यभिज्ञानं यद्यपि स्मरणस्मृत्योः सङ्गमः, स्मृतेः एव प्रत्यक्षे अन्तर्भावात् स्मृति प्रत्यक्ष विशिष्टस्य प्रत्यभिज्ञानस्यापि प्रत्यक्ष एव अन्तर्भावः। यदि स्मृतौ अन्तर्भावः इति वदामः, स्मृतिरपि प्रत्यक्ष एव अन्तर्भूतम्, अतः प्रत्यक्ष एव अन्तर्भवति खलु। अतः तन्न्यायेन प्रत्यभिज्ञानस्यापि प्रत्यक्ष एव अन्तर्भावः कार्यः भवति। अतः प्रत्यभिज्ञानमपि भिन्नं प्रमाणम् इत्येवं रूपेण उपादाय यद् विप्रतिपत्तिः न अवाप्तव्या। अतः उपपादयति, यथा स्मृतेः प्रत्यक्षेऽन्तर्भावः एवं सोऽयं देवदत्तः इति प्रत्यभिज्ञायाः अपि प्रत्यक्षे अन्तर्भावः। अस्मन्मते न अभावस्य भावान्तरत्वरूपत्वात् तज्ज्ञानस्यापि प्रत्यक्षे अन्तर्भावः। अभावः अग्रे प्रत्यभिज्ञा इति चेत् किं? प्रत्यक्ष स्मृत्योः सम्मिलितं ज्ञानं कथं भवति? सोऽयं देवदत्तः इत्युच्यते। श्रीरङ्गक्षेत्रे कश्चन दृष्टः, इदानीं स एव अत्र यद्वद्रौ समागतः, तदानीं पश्यतु स एव अयं योऽयमस्माभिः श्रीरङ्गे दृष्टः इति वदति। सः इति यदा उक्तं श्रीरङ्गक्षेत्रे तद्देशे तत्काले दृष्टस्य स्मरणम्। इदानीं सः इति कथनवेलायां स्मरणम्, अयम् इति कथनवेलायां प्रत्यक्षम्। यतोहि अत्रैव चक्षुषा दृश्यमानः वर्तते, सः पुरतः वर्तते, एतद्देशे वर्तते, एतत्काले वर्तते। पश्यन्तु, तद्देश तत्कालविशिष्टस्य एतद्देशे एतत्काले चक्षुषा ग्रहणं, तदानीं सः अयं सोऽयम् इत्येवं रूपेण भवति। देशान्तरे कालान्तरे दृष्टस्य देवदत्तस्य अस्मिन् देशे अस्मिन् काले दर्शनं, स एव प्रत्यभिज्ञा। तर्हि प्रत्यभिज्ञा का इति चेत् प्रत्यक्षमेव। स्मरणांशः अस्ति खलु इति चेत् स्मरणमपि प्रत्यक्षे एव अन्तर्भवति इति चेत् प्रत्यक्षमूलत्वात् प्रत्यभिज्ञायाः अपि पुनः प्रत्यक्षे एव अन्तर्भावः। प्रत्यक्षमूलायाः स्मृतेः यथा प्रत्यक्षे अन्तर्भावः, तथा प्रत्यक्षस्मृतिमूलायाः प्रत्यभिज्ञायाः अपि प्रत्यक्षे एव अन्तर्भावः इत्यर्थः। केचन अभावः अपि एकं प्रमाणम् इति वदन्ति। अभावः नाम अनुपलब्धिः। अत्र घटः अस्ति वा? न। कुतः नास्ति? न उपलभ्यते, अतः नास्ति। उपलब्धिरस्ति चेत् लभ्येत, न लभ्यते अतः अनुपलब्धिः। सो घटस्य अभावः घटस्य अनुपलब्ध्या एव अनिश्चीयते। व्यवहारे अपि अस्ति।
तत्र धनं नास्ति खलु नास्ति किमर्थं नास्ति गतवान् न उपलब्धम् अतः नास्ति इति वदामः अतः अनुपलब्धिः प्रमाणम् इत्येवं रूपेण अभावः अपि एकं प्रमाणम् इति वदन्ति तद्वदति अभावः कः भावान्तररूपः भावः नाम विद्यमानः भावान्तरम् इति चेत् अन्यः भावः भावान्तरं किमस्ति अत्र घटः नास्ति इति चेत् भूतलं वर्तते घटः अस्ति पश्यतु तत्र अत्र उपनेत्रं नास्ति इति चेत् किमस्ति आसनमस्ति अभावः भावान्तररूपः अन्यभावरूपेणैव वर्तते भूतलरूपेणैव वर्तते कुत्रापि अभावः अभावः इत्येवं रूपेण कश्चन पदार्थः न दृश्यते अपरः भावः एव दृश्यते तत्र प्रकोष्ठे धनं नास्ति इति चेत् किमस्ति प्रकोष्ठः अस्ति स्यूते नाणकं नास्ति इति चेत् स्यूतं वर्तते नाणकस्य अभावः स्यूतस्वरूपः धनस्य अभावः प्रकोष्ठस्वरूपः अत्र अल्मेरा मध्ये पुस्तकं नास्ति इति चेत् किमस्ति अल्मेरा वर्तते नाम कोऽर्थः पुस्तकाभावः अल्मेरा स्वरूपः भावान्तररूपः एव अतः अभावः अपि एकं पृथक् प्रमाणम् अनुपलब्धिः अपि एकं पृथक् प्रमाणम् इत्येवं रूपेण उपपाद्य अभावस्यापि एकं प्रामाण्यं यद् उच्यते तत् नाङ्गीक्रियते अतः वदति अभावस्य भावान्तररूपत्वात् तज्ज्ञानस्यापि भावान्तरं किं घटः एव प्रत्यक्षमेव तत् प्रत्यक्ष एव अभावस्य अन्तर्भावः अतः अनुपलब्धिः पृथक् प्रमाणं नास्ति अनुपलब्धिः प्रत्यक्षमेव न उपलब्धिः चेत् किं तत् प्रत्यक्षमेव खलु इत्यर्थः तत् कथम् इति उपपादयति भूतले घटात्यन्ताभावः इति चेत् भूतलमेव पश्यतु भूतले घटस्य अत्यन्ताभावः चेत् भूतलमेव एवमेव मृत्तिकावस्थायां घटस्य प्रागभावः वर्तते अत्र कुलालः अस्ति कुलालः वर्तते अत्र मृत्तिका वर्तते चक्रं वर्तते सलिलं वर्तते तदानीं मृत्तिका घटस्य प्रागभावः इति किं मृत्तिका एव भावान्तररूपमेव घटस्य ध्वंसः इति चेत् किं कपाल एव घटस्य ध्वंसः इति चेत् किं ध्वस्तः घटः इति चेत् कपालरूपेण विद्यमानः अथवा कपालिकारूपेण विद्यमानः कपालिका इति चेत् कपालः इति चेत् घटात् घट अभावः इति चेत् कोऽर्थः तत् सः कपालिकारूपमेव कपालिका तु भावान्तरमेव अतः अभावः इति चेत् अन्यः कश्चन भावपदार्थः एव भवति परस्परमभावोऽपि भवति अन्योन्याभावः अहं न भवान् भवान् अहं न इति चेत् अहं न इति चेत् त्वत्स्वरूपः मयि भवताम् अभावः इति चेत् मत्स्वरूपः भावान्तररूप एव खलु सोऽपि अतः अभावः इत्येवं रूपेण एकम् उपादाय तदाधारेण एकं पदार्थं वयं साधयामः इति कृत्वा स च अभावः प्राग्भावः प्रध्वंसाभावः अत्यन्ताभावः अन्योन्याभावः इत्येवं रूपेण विभज्य प्रदर्श्य युक्त्या प्रदर्श्य सर्वान् अस्मान् मूर्खान् भावयन्ति एते नैयायिकाः अतः वदति अभावः इत्याकारकः कश्चन पृथक् पदार्थः नास्ति अभावः इत्याकारकः भावान्तररूपः एव इति वेदान्तिनां विशेषतः विशिष्टाद्वैतिनां च सर्वेषाम् अभिमतम् अतः तद्दर्शयति अत्र घटध्वंसश्च कपालमेव अतः अभावः पृथक् प्रमाणं न भवति पृथक् नाङ्गीकर्तव्यम्
अभावस्यापि प्रत्यक्षे एव अन्तर्भावः। ऊहः इति भवति खलु, मया ऊह्यते इति, अनुमीयते इतिवत् ऊह्यते इति उच्यते। अनुमीयते इति चेत् तत्र व्याप्तिज्ञानं प्रमाणं भवति। ऊह्यते इत्यत्र तादृशं किमपि प्रबलं प्रमाणं न भवति। किमुच्यते? प्रायः पुरुषेण अनेन तत्र भवितव्यम्। इदानीं समयः 6:00 सन्ध्याकालः, अयं तु द्विजः, अतः सः प्रायः तत्र तटाकमध्ये एव सन्ध्योपासनशीलः भवेत् इति वदामः। भवेदिति ऊहां कर्तुं शक्नोति। सः कदाचित् स्वकीयकार्यान्तरव्यापृत्या न गच्छेदपि, स्वकीय देह आलस्यादिना गृहे एव कुर्यादपि। तत्र किमपि स्पष्टं प्रमाणं नास्ति। भवेदेव इति निश्चित्य उपपादयितुं किमपि लिङ्गं नास्ति तत्र। अत्र धूमरूपं लिङ्गं वर्तते, अतः धूमस्य कारणभूतः वह्निः भवेदेव। तत्र प्रमाणं किमिति चेत् यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिज्ञानं। व्याप्तिज्ञानरूपप्रमाणस्य आधारेण यत्र निश्चीयते अदृश्यमानः वह्निः तत्र अनुमितिः। प्रायः भवितव्यम् अनेन पुरुषेण इति प्रायिकवचनं भवति खलु, सः ऊहः। अतः वदति प्रायेण पुरुषेण अनेन भवितव्यम् इत्येतत् ऊहः। तदपि भवितव्यम् इति चेत् तत् प्रायिकं वचनं, तत् ऊहरूपं। तदपि प्रत्यक्षमेव, अप्रत्यक्षात् तद् भिन्नं न भवितुमर्हति। पुरः किं संज्ञकोऽयं वृक्षः इति, पठन्तु। पुरः किं संज्ञकोऽयं वृक्षः इति अनध्यवसायो ज्ञानं संशयः। संशयात्मकमपि ज्ञानं भवति। संशयः किं? किं संज्ञकोऽयम्? अयं किं नारिकेलवृक्षः अथवा किं तत् पूगीफलवृक्षः? पाक् पूगीफलवृक्षः अथवा नारिकेलवृक्षः? पूगीफलवृक्षं दृष्ट्वा नारिकेलसदृशमेव खलु अस्ति, अतः संशयो जायते किं संज्ञकोऽयं वृक्षः इति। अथवा तालफलवृक्षं दृष्ट्वापि किं संज्ञकोऽयं वृक्षः इत्यपि पृच्छति। स्थाणुर्वा पुरुषो वा इति संशयः। एतयोः अपि नाम संशय ऊहयोः अपि प्रत्यक्षे एव अन्तर्भावः। प्रत्यक्षमेव खलु, इन्द्रियेणैव खलु पश्यति। तत् पूगीफलवृक्षं भवति चेत् तदपि इन्द्रियेणैव पश्यति, तालफलवृक्षं भवति चेदपि तत् इन्द्रियेणैव पश्यति। प्रत्यक्षात्मकमेव तत्। प्रत्यक्षे एव अन्तर्भावः, प्रत्यक्षात् किञ्चित् भेदः, तावदेव। पुण्यपुरुषनिष्ठा प्रतिभापि प्रत्यक्षे अन्तर्भवति। केषाञ्चित् कृते प्रतिभा भवति, अपेक्षितं ज्ञानम् अपेक्षितसमये समायाति, अपेक्षितसमये एव तद्विषयं सम्यक् उपपादयन्ति। तदानीं पश्यतु तं तदीयां प्रतिभां। तदपि क्रमेण व्यवस्थितरीत्या उपपाद्य तत्कार्यं साधयति। सा प्रतिभा पुण्यपुरुषनिष्ठा, स्वकीय अदृष्टात्। अपेक्षितं प्रमाणादिकं सर्वमपि उपलभ्यते, युक्त्यादिकमपि क्रमेण उपस्थाप्य संसाधयति, सर्वेपि अङ्गीकुर्वन्ति। तत् प्रतिभायाः फलं। प्रतिभापि का इति चेत् सापि प्रत्यक्षरूपा एव। स्वेन यद् युक्त्यादिकं प्रमाणादिकं सर्वम् अधिगतमासीत् तदेव इदानीं साधनरूपेण स्मृत्वा अत्र योजयति। दृष्टस्य अनुभूतस्यैव खलु स्मरणं कृत्वा योजयति। अत्र सर्वेषां कृते भवति इति नास्ति। अस्माकं तु कदाचित् प्रमुषितं भवेत्, समये स्मृतं न भवेत्,
समये उपलब्धमपि न भवेत् केषाञ्चित् कृते एवं नास्ति सर्वं समाहितं भवति व्यवस्थितं भवति अनुसन्धानपूर्वकं भवति युक्तियुक्तम् उपपाद्य सर्वमपि साधयन्ति तत् प्रतिभया भवति प्रतिभा अपि प्रत्यक्षमेव अतः प्रतिभायाः अपि पुण्यपुरुषनिष्ठायाः प्रत्यक्षे एव अन्तर्भावः परमपुरुषस्य अनुसन्धानं कुर्वाणाः उपासनं कुर्वाणाः अपि स्वप्रतिभया एव युक्तियुक्तक्रमेण शास्त्रोक्तवचन आनुगुण्येन दिव्यसूरिवचनानाम् अनुसन्धानपूर्वकं युक्तियुक्तरीत्यैव अनुसन्धानं कुर्वन्तः प्रतिभया जागृताः भूत्वा झटिति अस्मत्कृते अपि अनुसन्धानं कारयन्ति बहवः कदाचित् एतस्य प्रतिभां पश्यतु श्रुतं किमपि वेदवाक्यं स्मरति किमपि दिव्यप्रबन्धादिषु उक्तम् अर्थतत्त्वादिकम् अनुभवविशेषादिकं व्याख्यानादिषु विद्यमानमपि स्मृत्वा स्पष्टरूपेण उपपादयति प्रतिभां पश्य इत्येव वदामः तेषां प्रतिभा कदाचित् क्रमेण अभ्यासेन एवं रूपेण सिद्धा भवति यं कमपि विषयं यदा कदापि समानाय्य तस्य पुरस्तात् स्थापयन्तु उपस्थापयन्तु सः तं विषयमवलम्ब्य तत्तादृशमेव प्रतिभापूर्णं प्रवचनं प्रमाणादिपुरस्सरम् उपपादयितुं समर्थो भवति तदानीमेव खलु वयं वदामः तस्य प्रतिभां पश्यतु कमपि शीर्षकं यच्छन्तु ते उपपादयन्ति व्याख्यानं कुर्वन्ति व्याख्यानेपि सर्वान् आकृष्य विषय उपपादनं सर्वे यथा स्वीकुर्युः तथा उपपादयन्ति सा प्रतिभा तदपि प्रत्यक्षमेव ततः प्रत्यक्षे एव अन्तर्भावः तस्यापि एतत् सर्वं भवतो स्वप्नं भवति भ्रमात्मकं ज्ञानं भवति तर्हि भ्रमात्मकं ज्ञानं कीदृशं स्वप्नज्ञानं कीदृशं तत्र सर्वत्रापि भ्रमाप्रमविभागः अस्ति वा न वा कथम् अभ्युपगन्तव्यं तत्र पूर्वजानां शास्त्रवचनानाम् अनुमतिः कीदृशी वर्तते इत्येवं रूपेण जिज्ञासायां सत्याम् अग्रे वदति भ्रमस्यापि भ्रमस्थाने ख्यातिः कीदृशी भवति ख्यानं ख्या प्रकथने ख्यातिः भानम् इत्यर्थः भ्रमस्थाने भानं भवति खलु तत् कस्य भानं भवति कीदृशं तत् इत्येवं रूपेण जिज्ञासायां सत्यां तदुपपादयति तदग्रिमे वर्गे आलोकयामः यथार्थं सर्वविज्ञानम् इति वेदविदां मतम् इत्यादि।